श्रीनवग्रहकवचं शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धः जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुअपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धः जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुअपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च
गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्ध जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्ध जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत
बद्धो मुच्येत बन्ध जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्ध जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्ध जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्याशुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः
मुखम् अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्ध जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखम् अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्ध जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखम् अङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिजीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयो अष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा हंसौ राशि सदा पातु योगास्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदाः अणिमादीनि सर्वाणि
लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या स प्रयतः सुधीः च चिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थे धनमाप्नुयात् दारार्थे लभते भार्यां स्वरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्ध जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनामगमः सर्वपापै प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः।